श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ करन्यासः ॐ अस्य श्रीमद्भगवद्गीतामालमन्त्रस्य भगवान् वेदव्यासऋषिः अनुष्टुप्छन्दः श्रीकृष्णपरमात्मदेवता अशोचानन्वशोचस्त्वम् प्रज्ञावादांश्च भाषसे इति बीजम् सर्वधर्मान् परित्यज्य मामेकम् शरणम् व्रज इति शक्तिः अहम् त्वा सर्वपापेभ्यो मोक्ष माशु माशुच इति कीलकम् नैनम् छिन्दन्ति शस्त्राणि दहति पावक इति अङ्गुष्टाभ्याम् नमः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः इति तर्जनिभ्यां नमः अच्छेद्योयमदाह्योऽयमक्लेद्यो शोष्य एव च इति मध्यमाभ्यां नमः नित्यः सर्वगतस्थानु रचलोऽयम् सनातन इति अनामिकाभ्यां नमः पश्यमे पार्थरूपाणि शतशोथ सहस्रश इति कनिष्ठिकाभ्याम् नमः नानाविधानि दिव्यानि नानावर्णाकृतीनि च इति करतरकरपृष्ठाभ्याम् नमः इति करण्यासः अथ हृदयादिन्यासः नैनं छिन्दन्ति शस्त्राणि नैनन्दहति पावक इति हृदयाय नमः न चैनं क्लेदयन्त्यापो न शोषयति मारुत इति शिरसे स्वाहा अच्छेद्योयमदाह्योऽय मक्लेद्यो शोष्य एव च इति शिखायैव षट् नित्यसर्वगतस्थानो सर्वगतस्थानो रचलोऽयं सनातन इति कवचाय हुङ् पश्चिमे पार्थरूपाणि शतशोऽथ सहस्रश इति नेत्रत्रयाय वौषट् नानाविधानि दिव्यानि नानावर्णाकृतीनि च इति अश्राय फट् श्रीकृष्णप्रीत्यर्थे पाठे विनियोगः ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयम् व्यासेन ग्रथिताम् पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीम् भगवतीमष्टादशाध्यायिनी मम् मनुसन्दधामि भगवद्गीते भवद्वेषिणी नमोऽस्तुतीव्यास विशाल बुद्धि पुल्लारविन्दयतपत्र नेत्र येन त्वया भारत तैलपूर्ण प्रज्वालितो ज्ञानमय प्रदीपः प्रपन्न पारिजाताय तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः वसुदेवसुतम् देवम् कंसचानूरमर्दनम् देवके परमानन्दम् कृष्णम् वन्दे जगद्गुरुम् भीष्म जोन तटा जयद्रथ जला गान्धार नीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थाम विकर्ण घोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरण नदी केशवः पाराशर्यवचः सरोजममममलम् गीतार्थगन्धोत्कटम् नानाख्यानकेसरम् हरिकथा सम्बोधनाबोधितम् लोके सज्जन षट्पदैर्हरः पेपीयमानम् मुदा भूयाद् भारतपङ्कजम् कलिमल श्रेयसे मूकं करोति वाचालं पंगुं लङ्घयते गिरिम् यत्कृपातमहं वन्दे परमानन्दमाधवम् अथ गीतामहात्म्यम् गीताशास्त्रमिदं पुण्यम् यः पठेत् प्रयतः पुमान् विष्णोः पदमवाप्नोति भयशोकादिवर्जितः गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्म च मलनिर्मोचनम् पुंसाम् जलस्नानम् दिने दिने सकृद्गीताम् भसि संसारमलनाशनम् गीता सुगीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयम् पद्मनाभस्य मुखपद्माद्विनिःसृता भारतामृत सर्वस्वम् विष्णोर्वक्त्राद्विनिःसृतम् गंगो पुनर जन्मन दो गीता गङ्गोदकम् पीत्वा पुनर्जन्म न विद्यते सर्वोपनिषदो गा दुग्धा गोपालनन्दनः पार्थो वत्सः सुधिर्भोक्ता दुग्धम् गीतामृतम् महत् एकम् शास्त्रम् देवकी पुत्रगीत मेको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकम् तस्य देवस्य सेवा अथ ध्यानम् शान्ताकारम् भुजगशयनम् पद्मनाभम् सुरेशम् विश्वाधारम् गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तम् कमलनयनं योगिभिर्धनगम्यम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् यम् ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैर् वेदैः साङ्गपदक्रमोपनिषदेर् गायन्ति यं सामगाः ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यं योगिनो यस्या विदुसुरा देवाय तस्मै नमः देवाय तस्मै नमः ॐ श्रीपरमात्मने नमः अथ प्रथमोऽध्यायः धृतराष्ट्रौवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकम् व्यूढम् दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजावचनमब्रवीत् पश्यैताम् पाण्डुपुत्राणा माचार्य महती चमु व्यूढाम् द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरामहेश्वासा भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चैकितानः काशिराजश्च वीर्यवान् पुरुजित्कुन्तिभोजश्च शैव्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व महारथाः अस्माकम् तु विशिष्टा ये तान्निबोध द्विजोत्तम नायका मम सैन्यस्य सञ्ज्ञार्थम् तान् प्रवीमिते भवान् भीष्मश्च कर्णश्च नृपश्च समितिञ्जयः अश्वत्थामाविकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणास् सर्वे युद्धविशारदाः अपर्याप्तम् तदस्माकम् बलम् भीष्माभिरक्षितम् पर्याप्तम् भी त्विदमेतेषाम् बलम् भीमाभिरक्षितम् भी अयनेषु च सर्वेषु यथाभागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षम् कुरुवृद्धः पितामहः सिंहनादम् विनद्योच्चैः शङ्खम् दध्नो प्रतापवान् ततः शङ्खाश्च भेर्यश्च मुखाः सहसैवाभ्य हन्यन्त स शब्दस्तु मुलोऽभवत् ततः स्वेतैर्हयैर्युक्ते महती स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतुः पाञ्चजन्यम् ऋषिकेशो देवदत्तम् धनञ्जयः पौण्ड्रम् दद्मौ महाशङ्खौ भीमकर्मावृकोदरः अनन्त विजयम् राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सह देवश्च सुहोषमणिपुष्पकौ काश्यश्च परमेश्वासश्च शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकेश्चापराजितः द्रुपदो द्रौपदीयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहोश्च शङ्खान् दध्म पृथक् पृथक् स हृदयानि व्यदारयत् नभश्च पृथिवीम् चैव कुमूलोऽव्यनुनादयन् अथ व्यवस्थिताम् दृष्ट्वा धार्तराष्ट्रम् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषी तदा तदावाक्य मिदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथम् यावदेतान यावदेतान्निरीक्षेयम् योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यमस्मिन् रणसमुद्यमे योत्स्यमाना न वेत्सेऽहम् य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशो केषु गुडाके सेन भारत सेनयोरुभयोर्मध्ये आपयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषाम् च महीक्षिताम् उवाच पार्थपश्यैतान् समवेतान् कुरूनिति तत्रापश्यत्स्थितान् पार्थ पितृ नथ पिता महान् आचार्यान्मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखिंस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्त्येय सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विशीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमम् स्वजनम् कृष्ण युयुत्सुम् समुपस्थितम् सीदन्ति मम गात्राणि मुखम् च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवम् स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुम् भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयम् कृष्ण न च राज्यम् सुखानि च किन्नु राज्येन गोविन्द किम्भोगैर्जीवितेन वा एषामर्थे काङ्क्षितम् नो राज्यम् भोगाः सुखानि च त इमे वस्थिता युद्धे प्रणंस्त्यक्त्वा धनानि च आचार्याः पितरः तथैव च पितामहाः मातुलाश्वशुराः पौत्राश्च शालाः सम्बन्धिनस्तथा हन्तुमिच्छामि न मधुसूदन अपि त्रैलोक्यराज्यस्य राज्यस्य हेतोक्ति नु मही कृते निहत्य धार्तराष्ट्रान्नः कापीति स्याज्जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयम् हन्तुम् धार्तराष्ट्रान् स्वबान्धवान् स्वजनम् हि कथम् हत्वा सुखिनः श्याममाधव यद्यपेते न पश्यन्ति लोभोपहततेतसः कुलक्षय कृतम् दोषम् मित्रद्रोही च पातकम् कथम् न ज्ञेयमस्मावे पापादस्मान्निवर्तितुम् कुलक्षय कृतम् दोषम् प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलम् कृत्स्न मधर्मोऽभिभवत्युत अधर्माभिभवात्कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रियः स्त्रीषु दुष्टासु वार्ष्ण्येय जायते वर्णसङ्करः शङ्करो नरकायैव कुलघ्नानाम् कुलश्च च पतन्ति पितरो हेषाम् लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलघ्नानाम् वर्णशङ्करकारकैः उत्साद्यन्ते उत्साध्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्न कुलधर्माणाम् मनुष्याणाम् जनार्दन नरके नियतम् वासो भवतीत्यनुशुश्रुम अहो बत महत्पापम् कर्तुम् व्यवसिता वयम् यद्राज्य सुखलोभेन हन्तुम् स्वजनमुद्यताः यदि माम प्रतीकार मशस्त्रम् शस्त्रपाणयः दार्तराष्ट्रारणे हन्युस्तन्मे क्षेमतरम् भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य स शरम् चापम् शोकस विघ्नमानसः ओम् तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः